नमस्कारः। दशमश्रेण्याः मणिका-संस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयम् अपठित अवबोधनम् इति विषयं पठामः। प्रथमम् अनुच्छेदं पठामः। प्रकृतिः मनुष्यस्य उपकारिणी। मनुष्यैः सह तस्याः शाश्वतः सम्बन्धः। सा विविधरूपेषु अस्मिन् जगति आत्मानं प्रकटयति। पशवः, पक्षिणः, वनस्पतयः च तस्याः एव अङ्गानि। निराशाः, असहायाः जनाः तस्याः एव आश्रयं प्राप्नुवन्ति। सा स्वमनोहरेण सौन्दर्येण नीरसं हृदयम् अपि सरसं करोति। सूर्यः, चन्द्रः च तस्याः नेत्रे। शस्यश्यामला एषा भूमिः। विविधाः औषधयः, सकलानि खनिजानि च प्रकृतेः एव शोभा। सा तु नित्यम् एव एतैः साधनैः सर्वेषाम् उपकारं करोति। परम् अधन्यः अयं जनः कृतज्ञतां विहाय असाधुसेवितं पथं गच्छति। विविधानि कष्टानि च अनुभवति। नरः शाश्वतं सुखं वाञ्छति चेत् तर्हि प्रकृतेः प्रतिकूलं कदापि न आचरेत् इति। उपरिदत्तम् अनुच्छेदं पठित्वा अधोलिखितप्रश्नान् उत्तरामः। प्रथमः प्रश्नः। मनुष्यैः सह कस्याः शाश्वतः सम्बन्धः? अनुच्छेदे वाक्यं वर्तते। प्रकृतिः मनुष्यस्य उपकारिणी। मनुष्यैः सह तस्याः शाश्वतः सम्बन्धः इति। अतः अस्य प्रश्नस्य एकपदेन उत्तरं भवति प्रकृतेः इति। द्वितीयः प्रश्नः। प्रकृतेः का शोभा? अनुच्छेदे एतत् वाक्यम् एवं वर्तते। सूर्यः, चन्द्रः च तस्याः नेत्रे। शस्यश्यामला एषा भूमिः। विविधाः औषधयः, सकलानि खनिजानि च प्रकृतेः एव शोभा इति। अतः अस्य प्रश्नस्य एकवाक्येन उत्तरं वर्तते औषधयः, सकलानि खनिजानि च प्रकृतेः एव शोभा। तृतीयः प्रश्नः। रिक्तस्थानं पूरयामः। अयं जनः विहाय असाधुसेवितं पथं गच्छति। अनुच्छेदे एतत् वाक्यम् एवं वर्तते। परम् अधन्यः अयं जनः कृतज्ञतां विहाय असाधुसेवितं पथं गच्छति। विविधानि कष्टानि च अनुभवति इति। अतः अत्र प्रथमे रिक्तस्थाने परम् अधन्यः इति पदं पूरयामः। द्वितीये रिक्तस्थाने च कृतज्ञताम् इति पदं पूरयामः। अधुना वाक्यं भवति परम् अधन्यः अयं जनः कृतज्ञतां विहाय असाधुसेवितं पथं गच्छति। चतुर्थः प्रश्नः। सूर्यः, चन्द्रः च तस्याः नेत्रे। तस्याः इति सर्वनामपदं संज्ञापदस्य स्थाने प्रयुक्तम् अस्ति। अनुच्छेदे प्रसङ्गः प्रकृत्याः प्रचलति। अतः एव तस्याः इति सर्वनामपदं प्रकृत्यै प्रयुक्तम्। पञ्चमः प्रश्नः। सर्वेषाम् उपकारं करोति। अत्र सर्वेषाम् इति पदमाश्रित्य प्रश्ननिर्माणं कुर्मः। सर्वेषाम् इति पदम् आश्रित्य प्रश्ननिर्माणं भवति प्रकृतिः केषाम् उपकारं करोति इति। षष्ठः प्रश्नः। सा अस्मिन् जगति आत्मानं प्रकटयति। अत्र स्थूलपदयोः किं विशेष्यपदम्? अत्र
जगति इति संज्ञापदं वर्तते। संज्ञापदं विशेष्यं भवति। अतः अत्र जगति इति विशेष्यपदं वर्तते। अस्मिन् इति विशेषणपदं वर्तते। सप्तमः प्रश्नः। जगत् इदं भासमानं जायते। अत्र भासमानम् इति पदं कस्य विशेषणम्? जगत् इति संज्ञापदं वर्तते। जगत् इति संज्ञापदं नपुंसकलिङ्गे वर्तते। संज्ञापदं विशेष्यं भवति। भासमानम् इति पदमपि नपुंसकलिङ्गे वर्तते। अतः भासमानम् इति पदं जगत् इति पदस्य विशेषणं वर्तते। अष्टमः प्रश्नः। अस्य गद्यांशस्य समुचितं शीर्षकं लिखामः। गद्यांशे प्रकृतेः वैशिष्ट्यं प्रतिपादितम् अस्ति। अतः अस्य समुचितं शीर्षकं वर्तते उपकारिणी प्रकृतिः इति। अधुना द्वितीयम् अनुच्छेदं पठामः। अपठित अवबोधनम्। अहम् एकः छिन्नः द्रुमः अस्मि। ह्यः वने एकः नरः आगच्छत्। सः काष्ठाय मम शरीरम् अच्छिनत्। छेदनेन मे शरीरे अनेके व्रणाः जाताः। छुरिकायाः प्रहारेण शरीरात् अश्रुरूपाः जलबिन्दवः अपतन्। अकथनीया मम पीडा। हृदयं विदीर्णं जातम्। अश्रुभिः कण्ठः अवरुद्धः। मम अन्तकालः समीपे एव तिष्ठति। काष्ठानि एकत्रीकृत्य सः तु अगच्छत्। परं को अस्ति अत्र व्यथाकथाश्रवणाय? वृक्षान् छित्त्वा नरः प्रकृतिमातुः अङ्गानि नाशयति। इन्धनाय, कर्गदपत्राय, भवननिर्माणाय मम काष्ठस्य प्रयोगः भवति। किन्तु कुतः मे पत्राणि, पुष्पाणि, कुतः च रोगनिवारणाय औषधयः? निराश्रिताः भविष्यन्ति आश्रिताः खगाः, कीटपतङ्गाश्च। पन्थानः अपि छायाहीनाः भविष्यन्ति। आतपेन तप्तः श्रान्तः पथिकः अधुना कुत्र गमिष्यति? मम जीवने पुनः वसन्तर्तुः न आगमिष्यति। मित्राणि, उपरि दत्तां छिन्नवृक्षस्य आत्मकथां पठित्वा अधोलिखितान् प्रश्नान् उत्तरामः। प्रथमः प्रश्नः। छुरिकाप्रहारेण वृक्षस्य शरीरात् के अपतन्? अनुच्छेदे एतत् वाक्यम् एवं वर्तते। छुरिकायाः प्रहारेण शरीरात् अश्रुरूपाः जलबिन्दवः अपतन् इति। अतः अस्य प्रश्नस्य उत्तरम् एकपदेन वर्तते अश्रुरूपाः जलबिन्दवः इति। द्वितीयः प्रश्नः। वृक्षस्य काष्ठप्रयोगः कुत्र कुत्र भवति? अनुच्छेदे अस्य प्रश्नस्य उत्तरम् एवं वर्तते। इन्धनाय, कर्गदपत्राय, भवननिर्माणाय मम प्रयोगः भवति इति। अतः अस्य प्रश्नस्य पूर्णवाक्येन उत्तरम् एतत् वर्तते। इन्धनाय, कर्गदपत्राय, भवननिर्माणाय च। तृतीयः प्रश्नः। यथोचितपदेन रिक्तस्थानं पूरयामः। परं कोऽस्ति अत्र? अनुच्छेदे वाक्यं वर्तते परं कोऽस्ति अत्र व्यथाकथाश्रवणाय इति। अतः अस्मिन् रिक्तस्थाने व्यथाकथाश्रवणाय इति पदं पूरयामः। चतुर्थः प्रश्नः। कुतः रोगनिवारणाय औषधयः? अत्र किम् अव्ययपदम्? कुतः रोगनिवारणाय औषधयः इत्यत्र कुतः इति अव्ययपदम्। यतोहि रोगनिवारणाय इत्यत्र चतुर्थी विभक्तिः अस्ति। औषधयः इत्यत्र प्रथमा विभक्तिः वर्तते।
कुतः इति पदे तसिल् प्रत्ययः वर्तते। तसिलन्तम् अव्ययम् भवति, अतः कुतः इति अव्ययम् वर्तते। पञ्चमः प्रश्नः। आतपेन तप्तः पथिकः कुत्र गमिष्यति? अस्मिन् वाक्ये स्थूलपदयोः किं विशेषणपदम्? पथिकः इति संज्ञापदं वर्तते। संज्ञापदं विशेष्यं भवति। तप्तः इति पदं पथिकस्य विशेषणम् अस्ति, अतः अस्मिन् वाक्ये तप्तः इति पदं विशेषणं वर्तते। षष्ठः प्रश्नः। अकथनीया मम पीडा। अत्र मम इति सर्वनामपदं कस्मै प्रयुक्तम्? अकथनीया मम पीडा इत्यत्र मम इति सर्वनामपदं द्रुमाय प्रयुक्तम्, यतोहि गद्यांशे द्रुमः निजपीडां वर्णयन् अस्ति। सप्तमः प्रश्नः। आश्रिताः इति अस्य पदस्य विपरीतार्थकं पदं लिखामः। आश्रिताः अस्य पदस्य विपरीतार्थकं पदम् अनाश्रिताः इति भवति। अस्य गद्यांशस्य शीर्षकं लिखामः। अस्मिन् गद्यांशे वृक्षस्य व्यथायाः वर्णनं वर्तते, अतः अस्य गद्यांशस्य उचितं शीर्षकं वृक्षस्य व्यथा इति। अधुना तृतीयम् अपठित अवबोधनं पठामः। अस्मिन् अपठित अवबोधने संवादः प्रदत्तः अस्ति। अपठित अवबोधनम्। तव वस्त्राणि तु अतीव शोभन्ते। अये, अद्य तु मम जन्मदिवसः। एतत् परिधानं तु मम माता मह्यं क्रीतवती। तव पार्श्वे कति परिधानानि सन्ति? बहूनि नूतनपरिधानानि वर्तन्ते मम समीपे। तथापि अहं विशेष अवसरेषु नवीनपरिधानानां क्रयं करोमि। किं करिष्यसि एभिः परिधानैः? अत्र तत्र यदा कदा अवसरेषु धारयिष्यामि। तव समीपे कति परिधानानि? मम समीपे केवलं 5 परिधानानि सन्ति। अहं तैः सन्तुष्टास्मि। अहं तु पुस्तकप्रियास्मि। पुस्तकैः किं करिष्यसि? पुस्तकानि एव अस्माकं मित्राणि सन्ति। अद्यत्वे दिल्लीनगरे पुस्तकमेलापकं वर्तते। तत्र गत्वा पुस्तकानि एव क्रेष्यामि। किं पुस्तकैः परिधानस्य स्थानं नीयते? परिधानेभ्यः किं भवति? परिधानानि तु जीवनाय एव सन्ति, न तु जीवनं परिधानेभ्यः अस्ति। पुस्तकानि तु आजीवनम् उपकुर्वन्ति। साधु, एतत्तु मया न चिन्तितम्। अद्य प्रभृति अहमपि धनस्य सदुपयोगं पुस्तकेभ्यः एव करिष्यामि, न तु परिधानेभ्यः। उपरि लिखितं संवादं पठित्वा अधोलिखितानां प्रश्नानाम् उत्तराणि लिखामः। प्रथमः प्रश्नः। मञ्जुलायाः समीपे कति नूतनपरिधानानि आसन्? संवादी मञ्जुला कथयति, बहूनि नूतनपरिधानानि वर्तन्ते इति। अतः अस्य प्रश्नस्य एकपदेन उत्तरं वर्तते बहूनि इति। द्वितीयः प्रश्नः। पुस्तकप्रिया का आसीत्? ऋतिका पुस्तकप्रिया आसीत्, यतोहि संवादी ऋतिका वदति यत् अहं पुस्तकप्रिया अस्मि इति। अतः अस्य प्रश्नस्य एकपदेन उत्तरं वर्तते ऋतिका इति। तृतीयः प्रश्नः। मञ्जुला विशेष अवसरेषु किं करोति? संवादे मञ्जुला वदति, बहूनि नूतनपरिधानानि वर्तन्ते मम समीपे, तथापि अहं विशेष अवसरेषु नवीनपरिधानानां क्रयं करोमि इति। अतः प्रश्नस्य उत्तरं लिखामः। मञ्जुला विशेष अवसरेषु
नवीनपरिधानानां क्रयं करोति। चतुर्थः प्रश्नः। रिक्तस्थानं पूरयामः। जीवनं न अस्ति तु अजीवनम् उपकुर्वन्ति। एतत् वाक्यं संवादे एवं वर्तते। परिधानानि तु जीवनाय एव सन्ति, न तु जीवनं परिधानेभ्यः अस्ति। पुस्तकानि तु अजीवनम् उपकुर्वन्ति। अतः अत्र प्रथमे रिक्तस्थाने परिधानेभ्यः इति, द्वितीये रिक्तस्थाने पुस्तकानि इति पदं पूरयामः। पञ्चमः प्रश्नः। एतत्तु मया न चिन्तितम्। अत्र मया इति सर्वनामपदं कस्यै प्रयुक्तम्? मया इति सर्वनामपदं वर्तते। सर्वनामपदस्य प्रयोगः संज्ञायाः स्थाने भवति। अस्मिन् वाक्ये मया इति सर्वनामपदं मञ्जुलायै प्रयुक्तम्, यतोहि एतत्तु मया न चिन्तितम् इति वाक्यं संवादे मञ्जुला एव वदति। षष्ठः प्रश्नः। धनस्य सदुपयोगं पुस्तकेभ्यः एव करिष्यामि। अत्र स्थूलाक्षरम् आश्रित्य प्रश्ननिर्माणं कुर्मः। धनस्य सदुपयोगं केभ्यः करिष्यामि इति अस्य वाक्यस्य प्रश्ननिर्माणं भवति। सप्तमः प्रश्नः। अस्य संवादस्य समुचितं शीर्षकं लिखामः। अस्मिन् संवादे धनव्ययस्य विषये वार्तालापः अस्ति, अतः अस्य संवादस्य समुचितं शीर्षकं धनस्य सदुपयोगः इति। मित्राणि, अधुना अग्रिमम् अनुच्छेदं पठामः। अपठित अवबोधनम्। अहं पाटलपुष्पम् अस्मि। वृन्ते वसामि। पवनः मां मन्दं मन्दम् आन्दोलयति। दिने रविकिरणाः मां विकासयन्ति। रात्रौ ज्योत्स्ना मां लालयति। मम अनेके वर्णाः श्वेतः, पीतः, नारङ्गः, अरुणः, पाटलश्च। एतेषु रक्तिमः वर्णः जनेभ्यः सर्वाधिकं रोचते। यत्र सौन्दर्यं कमनीयतां च कवयः वर्णयितुम् इच्छन्ति मम उपयोगं कुर्वन्ति। अहं विवाहादिसमारोहेषु मण्डपानां शोभाम् आतनोमि। वरवध्वोः जयमालयोः अहं विलसामि। अहं मृदुना सुगन्धेन वातावरणं सुरभितं करोमि। मम स्वल्पकालजीवनमपि लोकहितम् आतनोति। अतः पूर्णं विकसितं मे रूपम् अभिनन्दन्ति जनाः। विकसितरूपे स्थितम् अहं मानवस्य निराशामयं जीवनम् अपि आशामयं करोमि। स्वगन्धं विकीर्य अन्ते प्रकृतिमातुः अङ्के स्वपिमि। मित्राणि, उपरि दत्तां पाटलस्य आत्मकथां पठित्वा अधोलिखितानां प्रश्नानाम् उत्तराणि लिखामः। प्रथमः प्रश्नः। एष अनुच्छेदः कस्य आत्मकथां वर्णयति? अस्मिन् अनुच्छेदे पाटलपुष्पस्य आत्मकथा वर्तते। अतः अस्य प्रश्नस्य एकपदेन उत्तरं वर्तते पाटलपुष्पस्य इति। द्वितीयः प्रश्नः। पाटलपुष्पं कुत्र वसति? अनुच्छेदे वाक्यं वर्तते अहं पाटलपुष्पम् अस्मि, वृन्ते वसामि इति। अतः अस्य प्रश्नस्य एकपदेन उत्तरं वर्तते वृन्ते इति। तृतीयः प्रश्नः। पाटलपुष्पस्य कति वर्णाः भवन्ति? अनुच्छेदे वर्णानां विषये एवम् उक्तम् अस्ति। मम अनेके वर्णाः श्वेतः, पीतः, नारङ्गः, अरुणः, पाटलश्च इति। अतः अस्य प्रश्नस्य पूर्णवाक्येन उत्तरं वर्तते पाटलपुष्पस्य वर्णाः श्वेतः, पीतः, नारङ्गः, अरुणः,
पाटलादयश्च भवन्ति। चतुर्थः प्रश्नः। मम स्वल्पकालजीवनम् अपि आतनोति। अनुच्छेदे वाक्यं वर्तते मम स्वल्पकालजीवनमपि लोकहितम् आतनोति। अतः पूर्णं विकसितं मे रूपम् अभिनन्दन्ति जनाः। अतः अस्मिन् रिक्तस्थाने लोकहितम् इति पदं पूरयामः। पञ्चमः प्रश्नः। मृदुना सुगन्धेन वातावरणं सुरभितं करोति। स्थूलपदयोः किं विशेष्यपदम्? यस्य काचित् विशेषता भवति तत् विशेष्यम् उच्यते। अत्र मृदुना इति पदं सुगन्धस्य विशेषता वर्तते। अतः सुगन्धेन इति विशेष्यपदम्। षष्ठः प्रश्नः। रात्रौ ज्योत्स्ना मां लालयति। अस्मिन् वाक्ये स्थूलपदस्य विपरीतार्थकं पदम् अनुच्छेदात् विचित्य लिखामः। रात्रौ इत्यस्य विपरीतार्थकं पदम् अनुच्छेदे दिने इति वर्तते। अनुच्छेदे वाक्यं वर्तते दिने रविकिरणाः मां विकासयन्ति, रात्रौ ज्योत्स्ना मां लालयति। सप्तमः प्रश्नः। वर्णनाय इत्यर्थे कः शब्दः प्रयुक्तः? वर्णनाय इत्यर्थे वर्णयितुम् इति तुमुन्नन्तः शब्दः प्रयुक्तः अस्ति। यतोहि तुमुन्नन्तः शब्दः अपि चतुर्थी विभक्तेः बोधकः वर्तते। अष्टमः प्रश्नः। वायुः अस्य समानार्थकं पदम् अनुच्छेदात् चित्वा एव लिखामः। वायुः इत्यस्य समानार्थकं पदम् अनुच्छेदे पवनः इति वर्तते। यतोहि अनुच्छेदे वाक्यं वर्तते पवनः मां मन्दं मन्दम् आन्दोलयति। नवमः प्रश्नः। मम अनेके वर्णाः। अत्र मम इति सर्वनामपदं कस्मै प्रयुक्तम्? मम इति सर्वनामपदं पाटलपुष्पाय प्रयुक्तम्। यतोहि अस्मिन् अनुच्छेदे पाटलपुष्पस्य आत्मकथा वर्तते। मित्राणि, अधुना अग्रिमम् अनुच्छेदं पठामः। अपठित अवबोधनम्। दक्षिणभारते सागरमध्ये एकं लघुद्वीपं वर्तते। तस्मिन् द्वीपे सागरतरङ्गैः क्षाल्यमानं प्राचीनं नगरं कन्याकुमारी इति अस्ति। एषा कन्याकुमारी त्रयाणां सागराणां सङ्गमस्थली। समुद्रजले प्रतिबिम्बितं सूर्योदयस्य दृश्यम् अद्भुतमेव। सूर्यस्य क्रमशः अरुणा, पीता, धवला च शोभा दर्शकान् मन्त्रमुग्धान् करोति। सागरस्य लहरीभिः क्षिप्तानां चित्रविचित्रवर्णानां शुक्तीनां वृष्टिः इव भवति। जलधितटे स्थितैः नारिकेल कदलीपादपैः परिवृता इव एषा नगरी। एकदा स्वामी विवेकानन्दः समुद्रजले स्थितायाम् एकस्यां बृहत् शिलायाम् उपविष्टः 3 दिनानि ध्यानमग्नः जातः। एतस्यां शिलायाम् एव अधुना विवेकानन्दकेन्द्रं विकसितम् अस्ति। अत्र आगत्य साधकाः ध्यानं, साधनां च कृत्वा जीवनं सफलं कुर्वन्ति। मित्राणि, उपरि लिखितम् अनुच्छेदं पठित्वा अधोलिखितान् प्रश्नान् उत्तरामः। प्रथमः प्रश्नः। त्रयाणां सागराणां सङ्गमस्थलस्य किं नाम? अनुच्छेदे वाक्यं वर्तते तस्मिन् द्वीपे सागरतरङ्गैः क्षाल्यमानं प्राचीनं नगरं कन्याकुमारी इति अस्ति। एषा कन्याकुमारी त्रयाणां सागराणां सङ्गमस्थली इति। अतः अस्य प्रश्नस्य एकपदेन उत्तरं वर्तते
कन्याकुमारी इति। द्वितीयः प्रश्नः। समुद्रजले प्रतिबिम्बितं कस्य दृश्यम् अद्भुतम्? अनुच्छेदे वाक्यं वर्तते समुद्रजले प्रतिबिम्बितं सूर्योदयस्य दृश्यम् अद्भुतम् एव इति। अतः अस्य प्रश्नस्य एकपदेन उत्तरं वर्तते सूर्योदयस्य। तृतीयः प्रश्नः। स्वामी विवेकानन्दः कुत्र 3 दिनानि ध्यानमग्नः जातः? स्वामी विवेकानन्दः समुद्रजले स्थितायाम् एकस्यां बृहत् शिलायाम् उपविष्टः 3 दिनानि ध्यानमग्नः जातः इति। यतोहि अनुच्छेदे वाक्यं वर्तते एकदा स्वामी विवेकानन्दः समुद्रजले स्थितायाम् एकस्यां बृहत् शिलायाम् उपविष्टः 3 दिनानि ध्यानमग्नः जातः। चतुर्थः प्रश्नः। वाक्यद्वयं योजयामः। अत्र साधकाः आगच्छन्ति, साधकाः ध्यानं कुर्वन्ति इति। अत्र आगत्य साधकाः ध्यानं कुर्वन्ति इति वाक्यं भवति। अत्र वाक्यं योजयितुं ल्यप्रत्ययस्य प्रयोगः कृतः अस्ति। पञ्चमः प्रश्नः। दक्षिणभारते सागरमध्ये एकं लघुद्वीपं वर्तते। स्थूलाक्षरं पदमाश्रित्य प्रश्ननिर्माणं कुर्वन्तु। अस्य वाक्यस्य प्रश्नः एवं भवति। दक्षिणभारते कुत्र एकं लघुद्वीपं वर्तते? षष्ठः प्रश्नः। रिक्तस्थानं पूरयामः। एतस्यां शिलायाम् एव अधुना विकसितम् अस्ति। अनुच्छेदे वाक्यं वर्तते एतस्यां शिलायाम् एव अधुना विवेकानन्दकेन्द्रं विकसितम् अस्ति इति। अतः अस्मिन् रिक्तस्थाने विवेकानन्दकेन्द्रम् इति पदं पूरयामः। सप्तमः प्रश्नः। सागरस्य लहरीभिः क्षिप्तानां शुक्तीनां वृष्टिः इव भवति। अत्र स्थूलपदयोः किं विशेष्यपदम्? संज्ञापदं विशेष्यम् उच्यते। अत्र शुक्तीनाम् इति संज्ञापदं वर्तते। अतः शुक्तीनाम् इति विशेष्यपदम्। अष्टमः प्रश्नः। अस्य अनुच्छेदस्य शीर्षकं लिखामः। अस्मिन् अनुच्छेदे कन्याकुमार्याः विषये उक्तम् अस्ति। अतः अनुच्छेदस्य शीर्षकं कन्याकुमारी इत्येव सम्यक् वर्तते। अनेन सह अपठित अवबोधनम् इति 9मः पाठः समाप्तः भवति। अग्रिमे पाठे पुनः मिलामः। भवतु तावत् शुभमङ्गलम्। धन्यवादः।